स्यात् सार्वभौम सर्वायुकान्ताद परार्थात् पृथिव्यै समुद्रपर्यन्ताया एकराजित तदसि श्लोको विहितो मर्तः परिवेष्टारो मर्तस्यावसन्तिः आवीक्षितस्य कामप्रे विश्वे देवा सभासद इति ॐ विश्वतश्चक्षुरुता विश्वतो मुखा विश्वतो बाहुरुता विश्वतस्पात् सम्बाहुभ्यां धमति सम्पतते द्यावा भूमि जनयं तदेव एकः हरि ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ॐ कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो शक्तिः प्रचोदयात् ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् सेवन्तिकावकुलचम्पकपाटलाब्जे पुण्णागजातिकरवे ररसालपुष्पै बिल्वप्रवालतुलसी दलमञ्जरीभिः त्वां पूजयामि शिवशङ्कर मे प्रसीदा नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिर्मया दत्ता